कृष्णवर्णाय खड्गहस्ताय अश्ववाहनाय सर्वालङ्कारभूषिताय करुप्पण्णस्वामी नमो नमः। तस्य रूपं ध्यायामि अनुवर्तते रुद्रं स्वसङ्गमे भूतानां सेनायां यदिष्ठति चन्दनेन अलङ्कृतं मधुरं गन्धं निर्गच्छति भूतात्मनां नियन्त्रकः चन्दनभीष्टेन आनन्दयति महाखड्गं प्रयुज्य दुष्टं विहरति शीघ्रम् आगच्छन्तु रक्ताक्षं कृष्णवर्णं च द्विभुजं मोहनाकृतिं खड्गं दण्डम् अभयकरहस्तं स्वामी करुप्पण्ण नमोस्तुते। स्वामी करुप्पण्ण नमोस्तुते। नीलमेघ करुप्पण्ण स्वामी नमो नमः। नीलमेघ करुप्पण्ण स्वामी नमो नमः। नीलमेघ करुप्पण्ण स्वामी नमो नमः।